अथ श्रीमद् रामायणे आदिकाव्ये सुन्दरकाण्डे अष्टषष्टितमः सर्गः। अताहमुत्तरं देव्या पुनरुक्तः स सम्भ्रमः। तव स्नेहान्नरव्याघ्रसौहार्दादनुमान्य वै एवं बहुविधं वाच्यो रामो दाशरथिस्त्वया। यदा मामाप्नुयाच्शीघ्रं हत्वा रावणमाहवे। यदि वा मन्यसे वीरा वैशाखाहमरिन्दमा कस्मिंश्चित् संवृते देशे विश्रान्तस्वो गमिष्यसि। मम चाप्यल्पभाग्याया सन्निध्यात् तव वीर्यवान्। अस्य शोकविपाकस्य मुहूर्तं स्याद्विमोक्षणम्। गते हि त्वयि विक्रान्ते पुनरागमनाय वै प्राणानापि सन्देहो मम स्यान् तत्र संशयः। तवादर्शनजः शोको भूयो मां परितापयेत्। दुःखपराभूतं दुर्गतां दुःखभागिनीम्। अयं च वीरसन्देहो तिष्ठतीव ममाग्रतः। सुमहां सत्त्वत्सहायेषु हर्यवृक्षेषु हरीश्वर। कथं नु खलु दुष्पारं तरिष्यन्ति महोदधिं। तानि हर्यवृक्षसैन्यानि तौ वा नरवरात्मजौ। त्रयाणमेव भूतानां सागरस्यास्य लङ्घने। शक्ति स्याद्वैनतेयस्य तव वा मारुतस्य वा। तदस्मिन् कार्यनिर्योगे वीरैवं दुरतिक्रमे। किं पश्यसि समाधानं ब्रूहि कार्यविदां वर। काममस्य त्वमेवैकः कार्यस्य परिसाधने। पर्याप्तः परवीरज्ञ यस्ते बलोदयः। बलै समग्रैर्यदि मां हत्वा रावणमाहवे विजयी स्वां पुरीं रामो नयेतत् स्याद्यशस्करम्। यताहं तस्य वीरस्य वनादुपदिना हृता रक्षसा तद्भयादेव तदा नार्हति राघवः। बलैस्तु सङ्कुलां कृत्वा लङ्कां परबलार्दनः। मां नय्येद्यदि काकुत्स्थस्तस्य सदृशं भवेत्। तद्यदा तस्य विक्रान्तम् अनुरूपं महात्मनः। भवत्याः वसूरस्य तदा त्वमुपपादय। ततर्दोपहितं वाक्यं प्रसृतं हेतुसंहितं। निशम्याहं ततः शेषं वाक्यमुत्तरमब्रुवम्। देवि हर्यवृक्षसैन्यानाम् ईश्वरप्लवतां वरः। सुग्रीवः सत्त्वसम्पन्नस्तवाब्दे कृतनिश्चयः। तस्य विक्रमसम्पन्नाः सत्त्ववन्तो महाबलाः। मनः सङ्कल्पसम्पातार्निदेशे हर्यसिताः। येषां नो परिणादस्तात् न तिर्यक् सज्जते गतिः। न च कर्मसु सीदन्ति महत्स्वमिततेजसः। असकृतैर्महाभागैर्वानरैर्बलदर्पितः प्रदक्षिणीकृता भूमिर्वायुमार्गानुसारिभिः। मद्विशिष्टाश्च तुल्याश्च सन्ति तत्र वनौकसः। मत्तः प्रत्यवरः कश्चित् नास्ति सुग्रीवसन्निधौ। अहं तावदिहा प्राप्तः किं पुनस्ते महाबलाः। न हि प्रकृष्टा प्रेष्यन्ते हीतरे जनाः। तदलं परितापेन देवि मन्युर्व्यपैतु ते। एकोत्पातेन वै लङ्काम् एष्यन्ति हरियूथपाः। मम पृष्ठगतौ तौ च चन्द्रसूर्या विवोदितौ। त्वत्सकाशं महाभागे नृसिंहावागमष्यतः। अरिग्नं सिंहसङ्काशं
क्षिप्रं द्रक्ष्यसि राघवम् लक्ष्मणं च धनुष्पाणिं लङ्काद्वारमुपस्थितम् न कदंष्ट्रायुधान् वीरान् सिंहशार्दूलविक्रमान् वानरान् वानरेन्द्रावान् क्षिप्रं द्रक्ष्यसि सङ्गतान् शैलाम्बुदनिकाशानां लङ्कामलयसानुषु नर्दतां कपिमुख्यानाम् अचिराच्रोष्यसि स्वर्णम् निवृत्तवनवासं च त्वया सार्धमरिन्दमम् अभिषिक्तमयोध्यायां क्षिप्रं द्रक्ष्यसि राघवम् ततो मया वाग्भिरदीनभाषिणा शिवाभिरष्टाभिरभिप्रसादिता जगाम शान्तिं मम मैथिलात्मजा तवासि शोकेन तदा विपीडिता ततो मया वाग्भिरदीनभाषिणा शिवाभिरिष्टाभिरभिप्रसादिता जगाम शान्तिं मम मैथिलात्मजा तवासि शोकेन तदा विपीडिता रामभद्रमहेश्वासा रघुवीर नृपोत्तमा बोधसास्यान्ताकस्माकं रक्षां देहि श्रियं च ते इत्यार्षे श्रीमद् रामायणे आदिकाव्ये सुन्दरकाण्डे अष्टषष्टितमः सर्गः। जय श्रीराम।